श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। देवोन्नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकां रङ्गे धामनिलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका निर्मग्नश्रुतिजालमार्गणदशा दत्तक्षणैर्वीक्षणैः अन्तस्तन्वदिवारविन्दगहनान् यौदन्वतीनामपां निष्प्रत्यूहतरङ्गरिङ्गणमिथः प्रत्यूढपातश्चठा डोलारोहसदोहलं भगवतो मात्स्यं वपुः पातु नः। अव्यासुर्भुवनत्रयीम् अनिभृतं कण्डूयनैरद्रिणा निद्राणस्य परस्य कूर्मवपुषो निःश्वासवातोर्मयः यद्विक्षेपणसंस्कृतो दधिपयः प्रेङ्खोलपर्यङ्किका नित्यारोहणनिर्वृतो विहरते देवः सहैव श्रिया गोपायेदनिशं जगन्ति कुहना पोत्री पवित्रीकृतब्रह्माण्ड प्रलयोर्मिघोषगुरुभिर्घोणारवैर्गुर्घुरैः यद्दंष्ट्राङ्कुरकोटिगाढघटना निष्कम्पनित्यस्तिथिः ब्रह्मस्तम्भमसौदसौ भगवती मुस्तेव विश्वम्भरा प्रत्यादिष्टपुरातनप्रहरणग्रामः क्षणं पाणिजैः अव्यात्रीनि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः यत्प्रादुर्भवनादवन्ध्यजठरा यादृच्छिकाद्वेधसां या काचित् सहसा महासुरगृहस्थूणा पितामह्यभूत् व्रीडाविद्धवदान्यदानवयशो नासीरधाटीभटः त्रय्यक्षं मकुटं पुनन्नवतो नस्त्रैविक्रमो विक्रमः यत्प्रस्तावत्समुच्छ्रितध्वजपटीवृत्तान्तसिद्धान्तिभिः स्रोतोभिः सुरसिन्धुरष्टसुदिशा सौदेषु दोधूयते क्रोधाग्निं जमदग्निपीडनभवं सन्तर्पयिष्यन् क्रमात् अक्षत्रामिह सन्ततक्षय इमां त्रिसप्तकृत्वक्षितिं दत्त्वा कर्मणि दक्षिणां क्वचन ताम् आस्कन्द्य सिन्धुं वसन् अब्रह्मण्यम् अपाकरोतु भगवान् आब्रह्मकीटं मुनिः पारावारपयोविशोषणकला पारीणकालानलज्वालाजालविहारहारिविशिखा व्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवानधर्मविरतिं तन्वी सतन्वीतनः फक्कत्कौरवपट्टनप्रभृतयः प्रास्तप्रलम्बादयः तालाङ्कस्य तथाविधा विहृतयस्तन्वन्तु भद्राणिनः
क्षीरं शर्करयेव याभिरपृथग्भूता प्रभूतैर्गुणैः आकौमारकमस्वदन्तजगते कृष्णस्य ताक्केलयः नाथायैव नमः पदं भवतु नश्चित्रैश्चरित्रक्रमैः भूयोभिर्भुवनान्यमूनि कुहना गोपाय गोपायते कालिन्दीरसिकाय कालीयफणिस्फार स्फटावाटिका रङ्गोत्सङ्गविशङ्कचङ्क्रमधुरा पर्यायचर्यायते भाविन्या दशया भवन्निह भवध्वंसाय न कल्पताम् कल्की विष्णुयशस्सुतः कलिकथा कालुष्यकूलङ्कषः निःशेषक्षतकण्टके क्षितितले धाराजलौघैर्ध्रुवं धर्मं कार्तयुगं प्ररोहयति यन्निस्त्रिंशदाराधरः इच्छामीन विहारकच्छप महापोत्रिन् यदृच्छाहरे रक्षावामनरोषराम करुणाकाकुत्स्थ हेलाहलिन् क्रीडावल्लभ कल्कवाहनदशा कल्किन्निति प्रत्यहं जल्पन्तः पुरुषाः पुनन्ति भुवनं पुण्यौघपण्यापणाः विद्योदन्वति वेङ्कटेश्वरकवौ जातं जगन्मङ्गलं देवेशस्य दशावतारविषयं स्तोत्रं विवक्षेत यः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभाजृम्भते कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।